व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयात्तनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यमित्यामःपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सुहृदयाः सज्जनाः एतस्य संस्कृत शौर्यमित्यामःपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, अद्यतः महाभाष्यस्य पंचमाध्यायस्य द्वितीयपादस्य व्याख्यानं प्रारभते। महाभाष्ये तावत् विभाषा तिलमाशोमा भंगाणुभ्यः इति सूत्रात् अयं पादः प्रारभ्यते। इतः पूर्वं धान्यानां भवने क्षेत्रे खै व्रीहिशाल्योर्ढक् यवकषष्टिकाद्यत् इति त्रीणि सूत्राणि यानि पठितानि सन्ति तेषु भाष्यग्रन्थः नास्ति। तत्र धान्यानां भवने क्षेत्रे खै इति यत् सूत्रं वर्तते तद्धान्य विशेषवाचिभ्यः षष्ठन्तेभ्यः भवने अर्थे क्षेत्रे अर्थे च तत्र भवने अर्थे क्षेत्रे अर्थे च खै प्रत्ययः भवति। एवं व्रीहिशाल्योर्ढक् इति सूत्रं व्रीहि शब्दात् शालि शब्दात् भवने क्षेत्रे विधेये अत्र ढक् प्रत्ययं विदधाति। अथ च यवक षष्ठी शब्दादपि अत्र यत् प्रत्ययः भवति तत्र भवने क्षेत्रे अविधेये अर्थे। तेव रूपेण एतेषां त्रयाणां सूत्राणां विचारः सामान्येन विहितः काशिका ग्रन्थे। तत्र धान्यानां भवने क्षेत्रे खै इति सूत्रस्य तत्र मौद्गीनं कौद्रवीणं कौलत्थीनम् इति प्रयोगाः। अथ च व्रीहिशाल्योर्ढक् इत्यस्य ब्रैहेयं शालेयं यवकषष्टिकात् यत् इत्यस्मात् इत्यस्य यव्यं यवक्यं षष्टिक्यम् इत्यादि प्रयोगाः अत्र कथिताः वर्तन्ते। यद् भाष्ये व्याख्यातं सूत्रं वर्तते विभाषा तिलमाशोमा भंगाणुभ्यः इति सूत्रविषये अत्र काशिकाकारः वदति तिल माश उमा भंगा अणु इत्येतेभ्यः षष्ठन्तेभ्यः प्रातिपदिकेभ्यः विकल्पेन यत् प्रत्ययः भवति भवने क्षेत्रे च अभिधेये। अत्र धान्यानां भवने क्षेत्रे खै इति सूत्रात् अत्र खै प्रत्ययस्य प्राप्तिर्भवति। तत्सूत्रम् अपवादत्वेन प्रबाध्य अनेन सूत्रेण अत्र यत् प्रत्ययस्य विधानं भवति। यतोहि एतत् सूत्र विकल्पेन कार्यं करोति इति कृत्वा पक्षे खै प्रत्ययस्य विधानं भवति। यदा अत्र उमाभङ्गयो रिप धान्यत्वम् आश्रितमेव। अत्र उमाभङ्गयोरपि धान्यत्वम् आश्रितम् इत्यस्य तात्पर्यं किमस्ति यत् अत्र काशिकाकारेण लिखितम्। अत्र यतोहि धान्यानां कथनं तत्र व्रीहयश्च मे माषाश्च मे तिलाश्च मे उद्गाश्च मे खल्वाश्च मे इत्यादि मंत्रे
तेषां धान्यवाचिनां शब्दानाम् उल्लेखः वर्तते। किन्तु अत्र सूत्रे यद् तिल माश उमा भंगा अणु एतेषां यद् विवेचनं वर्तते तत्र अणुतिल माशानां तु तत्र विवेचनं मिलति, किन्तु उमा भंगयोः धान्यत्वं कथं वर्तते इति विषये तत्र चिन्तनम् अस्ति। एतद् विषये तत्र शंका भवति। अत्र विषये अत्र काशिकाकारः भवति उमा भंगयोरपि धान्यत्वम् आश्रितम् एव। उमा शब्दः भंगा शब्दः इति एतौ शब्दौ अपि कमपि धान्य विशेषं कथयतः। तत्र कथं एतेषां तत्र ग्रहणं भवितुमर्हेत्। अत्र स्मृतिग्रन्थः वर्तते यत्र षण्सप्तदशानि धान्यानि इति कथितं वर्तते। षण्सप्तदशानि धान्यानि, तत्र षण्सप्तदशानि धान्यानि इति विषये अत्र उमा शब्दस्य भंगा शब्दस्यापि पाठः वर्तते। फलतः अत्र अनयोरपि धान्यत्वं सिद्ध्यति इति काशिकाकारेण प्रतिपादितम्। अतएव अत्र एतेभ्यः शब्देभ्यः एताभ्यां शब्दाभ्याम् अत्र यत् प्रत्ययस्य विधानं पक्षे कः प्रत्ययस्य विधानं च भवति। अत्र उदाहरणं दत्तं वर्तते तिलानां भवनं क्षेत्रं तिल्यं, यदा यत् प्रत्ययः तथा तिल्यं, यदा खञ् प्रत्ययः तथा तैलीनम्। एवं माशस्य भवनं क्षेत्रं वा मास्यं माशीणम्, उमायाः भवनं क्षेत्रम् इति उम्यम् औमीनं, भंगायाः भवनं क्षेत्रम् इति भंग्यं भांगीनम्, अणोः भवनं क्षेत्रम् इति अणव्यम् अणव्यम् आणवीनम् एवं रूपेण एतस्य प्रयोगाः अत्र दत्ताः सन्ति। अधुना भाष्य दृष्ट्या वयं विचारं कुर्मः। भाष्यकारः एतद्विषये किं कथयति। भाष्यकारः एतत् सूत्रस्य विषये कथयति तिलादिभ्यः खञ् च, तिलादिभ्यः खञ् प्रत्ययः भवति। तिलादिभ्यः खञ् इति वक्तव्यं। तिल्यं तैलीनं किमर्थमिदमुच्यते न यथा मुक्ते धान्यानां भवने क्षेत्रे खञ् इत्येव सिद्धम्। अर्थात न यथा मुक्ते अत्र यथा अर्थात यत् प्रत्ययः यदा न भवति तदा धान्यानां भवने क्षेत्रे इति सूत्रेण अत्र खञ् प्रत्ययः सिद्ध्यति। उच्यते न सिद्ध्यति। कथं महाविभाषा वाक्ये सिद्धे विभाषा ग्रहणम उत्सर्ग प्राप्त्यर्थमेव उच्यते। अर्थात यतो हि समर्थानां प्रथमाद्वा इत्यत्र महाविभाषा वर्तते। तो तस्याः महाविभाषायाः सत्त्वात् तयैव अत्र वाक्ये सिद्धे अत्र पुनः विभाषा ग्रहणं यत् वर्तते तर्हि उत्सर्ग प्राप्त्यर्थमेव, अर्थात् सामान्येन सूत्रेण यत् प्राप्तं भवति तदपि भवति इत्यर्थः इति एतस्य विभाषा ग्रहणस्य प्रयोजनं वर्तते। तेन यथा अत्र यत् प्रत्ययः भवति पक्षे खञ् प्रत्ययोऽपि जायते। अग्रे पुनः अत्र वार्तिकं वर्तते उमा भंगयोः अधान्यत्वात् धान्यानां क्षेत्रे खञ् इत्युच्यते। न उमा भंगे धान्ये, यदा अत्र उमा शब्दः भंग शब्दः अत्र भंगा शब्दः अत्र धान्यवाचिनो एतौ शब्दौ नास्तः, तर्हि अत्र प्रयोजनं खञ् विधानस्य कथमत्र सिद्ध्येत इति प्रश्नः उदेति। उच्यते चमेषु यत् पठते तद्धान्यं न चैते तत्र पठ्यते। चमेषु इत्युक्ते तत्र यः मन्त्रः वर्तते बृहयश्चमे माखाश्चमे तिलाश्चमे उद्गाश्चमे खल्वाश्चमे प्रियङ्गवश्चमे णवश्चमे श्यामाकाश्चमे मसूराश्चमे इत्यादि यः मन्त्रः वर्तते तत्र येषाम् उल्लेखः वर्तते तयेव सर्वे धान्यपदवाचिनः भवन्ति। तद्भिन्नाः धान्यपदवाचिनः न वर्तन्ते इति कृत्वा उमाभङ्गयोः तत्र पाठाभावात्
तत्रोल्लेखाभावात् नात्र धान्यवाचित्वम् तस्मात् हेतोः धान्यानां भवने क्षेत्रे सूत्रेण तत्र खञ् प्रत्ययस्य प्राप्तिरेव नास्ति तर्हि कथं प्रयोजनं भवता सिद्ध्येत इति प्रश्नः। चमेषु यत् पठ्यते तद्धान्यं न चैते तत्र पठ्यन्ते। अत्र निमित्ताभावात् ताभ्यां खञः अप्राप्तिः विभाषाग्रहणं तिलमाषणोभ्यः एव खञः प्राप्त्यर्थं स्यात्। अत्र चमेषु इति विषयकास् तत्र प्रदीपकारः कथयति यवाश्रमे माखाश्रमे तिलाश्रमे मुद्गश्रमे इत्यादि यत् सूत्रपत्र वर्तते यथा पूर्वम् अस्माभिः उक्तमासीत् तत्र ये धान्य वाचिनः शब्दः तेषां समेषाम् उल्लेखः तत्र जातः। अत्र उमा शब्दः भङ्गा शब्द इति न धान्यवाचिनो एतौ शब्दो इति कृत्वा अनयोः पाठः तत्र नास्ति। अथवा चमे शब्दस्य चम इति यन्मकारान्तं तदनुकरणं चम इति आगन्तुना चकारेण चम शब्दः भवति। चम शब्दो विद्यते येषु अनुवाकेषु ते चमाः चमपदवाच्याः ते तस्मिन् अध्याये वाजस्यम् इति अध्याये ये मन्त्राः पठिताः सन्ति अत्र छस्य लुग् वर्तते। तत्तर्हि खञ् ग्रहणं कर्तव्यं वा न वा कर्तव्यम् इति विषये अत्र चिन्तनं वर्तते। उच्यते न कर्तव्यम्। कथं प्रकृतम् अनुवर्तते अर्थात् विभाषा तिलमाशो मा भङ्गाणुभ्यः अत्र खञ् च इत्यपि करणीयं वा उच्यते न करणीयम्। कथं न करणीयं प्रकृतम् अनुवर्तते अर्थात् धान्यानां भवने क्षेत्रे खञ् इति सूत्रेण खञ् प्रत्ययस्य अनुवृत्तिर्भवति। अतएव अत्र उच्यते भाष्यकारेण क्व प्रकृतम् अनुवर्तते क्व प्रकृतं धान्यानां भवने क्षेत्रे खञ् इति प्रकृतं तस्मात् अनुवर्तते। यदि तत् अनुवर्तते व्रीहिशाल्योर्ढक यवयवकषष्टिकाद्यत् इति खञ् च इति खञ् अपि प्राप्नोति। तत्र खञ् इत्यस्य अत्र व्रीहिशाल्योर्ढ इत्यत्र यथा ढञ् प्रत्ययः तथैव खञ् प्रत्ययः एवं यव शब्दात् यवक शब्दात् षष्टिक शब्दात् यथा तत्र यत् प्रत्ययः तथैव तत्र खञ् प्रत्ययः अपि स्यात्। उच्यते सम्बन्धम् अनुवर्तिष्यते। सम्बन्धस्य तत्र अनुवर्तनं धान्यानां भवने क्षेत्रे एतेषां तत्र अनुवृत्तिर्भवति खञ् इत्यस्य अनुवृत्तिर्न भवति। यतोहि व्रीहिशाल्योर्ढक् भवति धान्यानां भवने क्षेत्रे खञ् भवति। यवयवक षष्टिकाद् यद् भवति धान्यानां भवने क्षेत्रे खञ् भवति। एवं रूपेण तेषामपि तथा सम्बन्धः भवेत्। विभाषा तिलमाशो मा भङ्गाणुभ्यः भवने क्षेत्रे खञ् ग्रहणम् अनुवर्तते। अर्थात् विभाषा तिलमाशो मा भङ्गाणुभ्यः इति सूत्रे अत्र धान्यानां भवने क्षेत्रे खञ् इत्यस्मात् भवने क्षेत्रे खञ् इति ग्रहणम् अनुवर्तते। धान्यानाम् इत्यस्य अनुवृत्तिर्न भवति। अतः ये धान्यविशेषवाचिनः न सन्ति एवं भूता ये शब्दाः सामान्यवचनेन तत्र वाचकाः वर्तन्ते तेभ्यः अपि तत्र यत् प्रत्ययः भवति तेन उमा शब्दादपि भङ्गा शब्दादपि यत् प्रत्ययः स्यात् न कश्चन दोषः इति प्रतिपादयति। धान्यानाम् इति निवृत्तम्। अथवा मण्डूकप्लुतयोधिकाराः भवन्ति। यथा मण्डूकः उत्प्लुत्य गच्छन्ति तद्वत् अत्रापि अधिकारः अर्थात् अत्र खञ् प्रत्ययस्य अधिकारः सोऽपि तत्र एवं तो तेन किं भवति अत्र ये अत्र उमा शब्दः यः भङ्गा शब्दः एतो धान्यवाचिनौ न स्तः तर्हि तत्रापि दोषः नास्ति। अथवा मण्डूकप्लुतयाधिकाराः मण्डूकाः उत्प्लुत्य गच्छन्ति तद्वत् तत्रापि अधिकारः अर्थात् धान्यानां भवने क्षेत्रे खञ् इत्यस्मात् सूत्रात्
अत्र खञ् इत्यस्य मण्डूकप्लुति न्यायेन अत्र अनुवर्ते भवति इति कथनस्य तात्पर्यम्। यत्रैव आर्थित्वं तत्रैव अधिकाराः सम्पद्यन्ते। यत्र तत्र आर्थित्वं नाम यत्रैव तस्य प्रयोजनं तथा वर्तते। अत्र तिलमाशोमा भङ्गाणुभ्य इति सूत्रे तत्र खञ् प्रत्यय विधानस्य प्रयोजनं वर्तते वैकल्पिकी प्रवृत्तेः एतस्य सूत्रस्य सत्त्वात् इति अत्र प्रतिपादितवान्। अत्र ग्रन्थकारः अग्रे उच्यते अथवा अन्यवचनात् चकाराकरणात् प्रकृतस्य अपवादः विज्ञायते यथा उत्सर्गेण प्रसक्तस्य अपवादः। अर्थात धान्यानां भवने क्षेत्रे खञ् इति सूत्रस्य विभाषा तिलमाशोमा भङ्गाणुभ्यः इति सूत्रम् अपवादसूत्रं वर्तते। अतएव लिखितम् अत्र वर्तते अन्यवचनात् चकारकरणात् प्रकृतस्य अपवादः विज्ञायते। प्रकृतस्य अर्थात धान्यानां भवने क्षेत्रे खञ् इति सूत्रस्य एतत् सूत्रम् अर्थात विभाषा तिलमाशोमा भङ्गाणुभ्यो इति सूत्रम् अपवादसूत्रं वर्तते। यथा उत्सर्गेण प्रसक्तस्य अपवादः, उत्सर्गेण सामान्य शास्त्रेण प्रसक्तस्य प्राप्तस्य अपवादत्वा प्रवाद्य कार्य विधायकम्। तो अन्यस्य प्रत्ययस्य वचनात् चकारस्य च अनुकर्षणस्य अकरणात् प्रकृतस्य खञ् ठञ्यतो इति बाधको भविष्यतः। तात्पर्यम् इदमस्ति यत् अत्र चकारेण खञ् प्रत्ययस्य अनुकर्षणं भवति, तेन अत्र खञ् प्रत्ययोऽपि भवतः। अतएव अत्र लिखितं भगवता भाषा अन्यस्य प्रत्ययस्य वचनात् चकारस्य अनुकर्षणार्थस्य अकरणात् प्रकृतस्य खञ् ठग् यतो बाधको भविष्यतः। खञ् अर्थात धान्यानां भवने क्षेत्रे खञ् इति सूत्रेण प्राप्त तत्र प्राप्तस्य खञ् अपवादत्वम् अवादत्वेन प्रवाद्य। अत्र किं भवति? यत् प्रत्ययः भवति पक्षतः खञ् प्रत्ययो भवति। अतएव अत्र उच्यते अन्यस्य प्रत्ययस्य वचनात् चकारस्य च अनुकर्षणार्थस्य अकरणात् प्रकृतस्य खञ् ठग् यतो बाधको। तो प्रकृतस्य खञ् प्रत्ययस्य ठक् प्रत्ययः यत् प्रत्यय एतो बाधको भविष्यतः यथा तो एतस्मिन् विषये अत्र चिन्तनीयमस्ति यत् खञ् ठग् यतो बाधको भविष्यतः यथा उत्सर्गेण प्रत्यक्षस्य अपवादः बाधकः भवति। एतद्विषये अत्र कैयटः कथयति उत्सर्गस्य अन्यत्र चरितार्थत्वात् अपवाद विषये प्रवृत्तिः संदिग्धा। उत्सर्गस्य अन्यत्र चरितार्थत्वात् उत्सर्गशास्त्रम् अन्यत्र चरितार्थम् अपवाद विषये प्रवृत्तिः संदिग्धा इति असंदिग्धेन अपवादेन असौ बाध्यते। एवं खञ् उत्तरार्थायाम अनुवृत्तौ नान्तरीयोपस्थान संभवात् संदिग्ध प्रवृत्तित्वात् संदिग्ध प्रवृत्तिभ्यां ढग यद्भ्यां बाधा ढग यद्भ्यां तत्र बाधा भवति। धान्यानाम् इत्यनेन प्राप्तस्य खञ् ढग यतौ अपवादौ न तु तत्र अनुवृत्तिर्भवति, तत्र अनुवृत्तिर्न भवति। सः नित्यस्य इति साधर्म वैधर्म्य संभवात् यथा उत्सर्गेण प्रसक्तस्य इति कथनं वर्तते भाष्यकारस्य इति कैयटस्य कथनम्। अत्र अन्य विषये अत्र परिहारं विदधाति भाष्यकारः। अथवा एतद् ज्ञापयति अनुवर्तते नाम विधयः न च अनुवर्तनादेव भवन्ति। विधयः अनुवर्तन्ते, विधीनाम् अनुवर्तनम् उत्तरसूत्रेषु भवति। कदाचित् इत्थमपि दृश्यते यत्
न च अनुवर्तनादेव भवन् अनुवर्तनं जातं तेन तेषां विधानमपि स्यात् इति तु आवश्यकं नास्ति। तर्हि कदा भवति? किं तर्हि यत्नात् भवन्ति। यदा यत्नः क्रियते तदा एतेषां विधानं भवति। अर्थात् अत्र विभाषा ग्रहणमेव अत्र ज्ञाप्यते। अनुवर्तमानाः अपि अधिकाराः यत्र यत्नः विभाषा ग्रहणादिकमस्तु तत्रैव भवन्ति न अन्यत्र इति ज्ञापनं तत्र करिष्यते। एवम् अग्रे तावत् उच्यते अथवा यथा मुक्ते धान्यानां भवने क्षेत्रे ख इत्येव सिद्धम्। अर्थात् यदा अबाधत्वात् यत् प्रत्ययः भवति तत्र, किन्तु यदा यत् प्रत्ययः न प्रवर्तते तर्हि तस्मिन् विषये धान्यानां भवने क्षेत्रे ख इति सूत्रेण ख प्रत्ययस्य विधानं भवति। एतदर्थम् अत्र उक्तं वर्तते। ननु चोक्तं न सिद्ध्यति किं कारणं अभङ्गयोः अधान्यत्वात्। अर्थात् उमा शब्दः भङ्गा शब्दः इति एतौ धान्यवाचिनौ न स्तः। तर्हि धान्यानां भवने क्षेत्रे सूत्रेण कथं स्यात्? उच्यते धिनोतेर्धान्यम् एते चापि धनुतः। अर्थात् यस्य अत्र धननं भवति तदेव अत्र धान्यं कथ्यते। धेनुतः अथवा षण सप्तदशानि धान्यानि, षण प्रभृतीनि सप्तदश यानि सन्ति तानि अत्र धान्यवाचनानि अर्थात् अन्नबोधकानि भवन्ति। एष एतासाम् अत्र दोषः अभिवर्तते। अग्रे तावत् अत्रैव उच्यते यत्र अत्र तु अयं प्रश्नः भवति यत् षण्सप्तदशानि धान्यानि एतेषाम् उल्लेखः अत्र तु नास्ति, किन्तु ज्ञात्वा अयं जनः वदिष्यति तस्मिन् विषये अनन्तरम् अर्थात् अपरदिने। अतः एतत् सूत्रस्य व्याख्यानम् अत्रैव परिपूर्णतां गच्छति। अग्रे सूत्रं वर्तते यथा मुख सम्मुखस्य दर्शनः ख इति सूत्रं वर्तते। एतस्य सूत्रविषये काशिकाकारः कथयति यत् यथा मुख शब्दात् सम्मुख शब्दात् षष्ठ्यन्तात् दर्शनः इत्यस्मिन् अर्थे अत्र ख प्रत्ययः भवति। दृश्यते अस्मिन् इति दर्शनः आदर्शादिः प्रतिबिंबाश्रयः सः दर्शनः उच्यते। निपातनात् सादृशे अत्र अव्ययीभावः वर्तते। यथा मुखम् इत्यत्र यथा मुखं दर्शनः यथा मुखीनः। यथा मुखं दर्शनः इति विग्रहे अत्र यथा मुख शब्दात् अत्र ख प्रत्ययः या खय प्रत्ययः तदापि अत्र अयं शब्दः सिद्धः भविष्यति। अत्र सर्वस्य मुखस्य दर्शनः इति सम्मुखीनः इति द्वितीयः प्रयोगः अत्र वर्तते। एवं प्रयोगद्वय विषये एतस्य चर्चा सूत्रस्य वर्तते अत्र भाष्ये काशिका ग्रन्थे। भाष्यकारः अपि कथयति सममुखेति किं निपात्यते। सम्मुखेन इत्यत्र सममुख इति विषये किं निपात्यते। सम्मुखेति समासस्य अन्तलोपः। सम्मुख शब्दे समासस्य अन्तलोपः निपात्यते। सममुखस्य दर्शनः सम्मुखीनः अत्र सम इति शब्दः। एवं चर्चा वर्तते। अग्रे तावत् वार्तिककारः कथयति सम्मुखेति समस्य अन्तलोपः। अत्र समशब्दः वर्तते। समानं मुखं यस्य सः सम्मुखः। अत्र सममुख इत्यत्र समघटकस्य मकारस्य यः अकारः तस्य लोपः भवति निपातनात्।
तो सम्मुखेति समासन्तस्य लोपः निपात्यते। तो एवं समम मुखम यत्र दर्शादौ प्रतिबिंबाश्रये सति दृश्यते स हि सम्मुखीनः इति प्रयोगः निपातनात्। तो एवं अत्र सम्मुखीन इति विषये अत्र कथितं वर्तते। सम्मुखं मुखं यस्मिन् दर्शावत् प्रतिबिंबाश्रये सति सः सम्मुखीनः इति प्रयोग दर्शनम् अत्र अर्थात् प्रयोगः भवति। सम शब्दस्य निपातस्य अर्थसंगत्यभावात् अनाश्रयेण। अत्र सम शब्दस्य अर्थः सम इति उपसर्गस्य अत्र ग्रहणो न भवति। प्रत्ययसंयोगेन आकार लोपः निपात्यमानः तदभावे न भवति, किन्तु प्रिया शब्देन तत्र अत्र सम शब्द निपातस्य अर्थसंगत्य भावात् अनाश्रयणं प्रत्यय संयोगेन अकार लोपः निपात्यमानः तदभावेन भवति। सम्मुखीनात् दर्शादि सादृश्यात् च अन्यः अपि अभिमुखावस्थानः सम्मुखीनः उच्यते इति कैयटः आह एतद्विषये। अग्रे सूत्रं वर्तते अनुपद सर्वान्नायानयं बद्धा भक्ष यति नेयेषु इति सूत्रं वर्तते। एतत् सूत्र विषये अत्र कथयति तावत् काशिकाकारः यत् अनुपदादिभ्यः शब्देभ्यः द्वितीयान्तात् प्रातिपदिकात् समर्थात् यथासंख्यं बद्धा भक्षयति नेह इत्येतेषु अत्र विषये तत्र अग्रे उच्यते एतस्मिन् विषये यत् बद्धा भक्षयति ने इत्येतेषु अर्थेषु ख प्रत्ययः भवति। तेन अनुरायामे सादृश्ये वा वर्तते। एवं तत्र सादृश्य अर्थः वर्तते। तो अनुपदं बद्धा उपानिति अनुपदीना अत्र सततम अर्थः वर्तते। एवं तो अत्रैव उच्यते अग्रे यत् अनुरायामे सादृश्ये वा अत्र अनु आयामे सादृश्ये च वर्तते। अनुपदं बद्धा उपानति अनुपदीना पद प्रमाणे इत्यर्थः। सर्वनामानि भक्षयति अत्र एतत् विषये काशिकाकारः वदति अनुपदं बद्धा अनुपदीना। तो एवं अत्र चिन्त्यते यत् अनुपदं बद्धा उपानत अनुपदीना पद प्रमाण इत्यर्थः। सर्वान्नानि भक्षयति सर्वान्नीनो भिक्षुः। अयः प्रदक्षिण अयः तत्र प्रसव्यं प्रदक्षिण प्रसव्यगामिनां शाराणां यस्मिन् परशारैः पदानां समावेशः भवति। एतत् सर्वं तत्र तस्य ग्रहणं तत्र अनेन भवति। ते समाहारे अग्रे तावत् उच्यते प्रदक्षिण प्रसव्यगामिनां कर्मणां प्रदक्षिण प्रसव्यगामिनां शाराणां यस्मिन् परशारैः पदानाम् असमावेशः स आयानयः। आयान इति शब्दस्य अर्थः का भवति। यतोहि बद्ध भक्ष यति नेय तो इति विषय अत्र वर्तते। बद्धा भक्ष अति एवमेव तत्र तत्र अयानय इत्यर्थः इति अर्थः वर्तन्ते।
तो एवं तत्र अनयः प्रसव्यम् इति उक्तम् अयः प्रदक्षिणम् अनयः प्रसव्यम् प्रदक्षिण प्रसव्यगामिनां शाराणां यस्मिन् परशारैः पदानाम् असमावेशः सः अयानयः अयानयं नेयः इति अयानयीयः शारः अत्र एवं रूपेण अत्र प्रयोगः अत्र साधितः आयान इति शब्दः अत्र अयानयीनः शारः इत्युक्ते फलक शिरसि स्थितः इत्यर्थः। तो एवं एतत् सूत्रस्य व्याख्यानम् अत्र काशिकाकारः करोति। भाष्यकारः एतस्य सूत्रस्य विषये कथयति यत् अयानयं नेयः इत्युच्यते तत्र न ज्ञायते कः अयः कः अनयः इति प्रश्नं भवति। तत्र भाष्यकारः कथति अयः प्रदक्षिणम् अनयः प्रसव्यम् प्रदक्षिण प्रसव्यगामिनां शाराणां यस्मिन् परैः पदानाम् असमवेशः भवति सः अयानयः उच्यते अयानयं नेयः अयानयीयः ईनः शारः अर्थात् अयान इति शब्दः तत्र ने अर्थे अत्र ख प्रत्यय कृते सति अयानयीनः शारः इति प्रयोगः सिद्ध्यति। एतस्मिन् विषये कैयटः कथयति अयनम् अयः इति गमनं मात्रम् अय शब्देन उच्यते तत्र प्रसेधस्तु अनय शब्देन इति विरुद्धार्थाभिधानात् अत्र अयानयं नेयः इत्यत्र अन्वय तत्र इति असमन्वय शंकया प्रश्नः वर्तते। एवं अयः प्रदक्षिणः एकदूतकारापेक्षया शारस्य प्रदक्षिणं गमनम् अयं द्वितीयापेक्षा प्रसव्यं वामपरपर्यायान्तं गमनम् अनयः इति रूढिवशात् कथितः वर्तते। तो एवं तत्र कैयटः अपि तस्य व्याख्यानं कृतवान्। अत्र अग्रे अत्र एतदेव व्याख्यानम् अत्र वर्तते। एतस्य सूत्रस्य भाष्यकारदृष्ट्या अधिकं व्याख्यानं नास्ति। अन्येपि ये टीकाकाराः एतस्मिन् विषये सामान्येन कथितवन्तः। तत्र सूत्रस्य स्वरूपं सूत्रस्य प्रयोजनविचारः तत्र प्रदीपकारेण उद्योतकारेण तथा विहितः वर्तते। अत्रैव सूत्रे व्याख्यानमेतत् विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।